मन पढ़ियौ ने। दुर्गा जी के ॐ अस्य श्रीचण्डीकवचस्य ब्रह्माणिकी छन्द चामुण्डा देवताङ्गन्यासोक्तमातरो बीजं दिग्बन्ध देवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच यद्गुह्यं परं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्न्या दह्यमानस्तु शत्रुमध्ये गतो रणे। विषमे दुर्गमे चैव भयार्ताः शरणं गता न तेषां जायते किञ्चित् अशुभं रणसङ्कटे। नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशे रक्षसे तान् न संशयः। प्रेतसंस्थास्तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी सिंहवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृकवाहना ब्राह्मणी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्याः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च सारङ्गमायुधमुत्तमम्। दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानि देवानां च हिताय। नमस्तेऽस्तु महारुद्रे महाघोरपराक्रम महाबले महोत्साहे महाभय विनाशिनि। त्राहि मां देवि दुःखप्रेक्षे शत्रूणां भयवर्धने प्राच्यां रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता दक्षिणेऽवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षे वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां कौमारी चैककन्या च कौमारी सिंहवाहना। दुर्गा माता की। जय। दुर्गा माता की। जय।